ॐ मौनव्याख्यप्रकटितपरब्रह्मतत्त्वं युवानां वर्षिष्ठान्ते वसदृशिगणैरावृतं ब्रह्मनिष्ठैः आचार्येन्द्रं करकलितचिन्मुद्रमानन्दरूपं स्वात्मारामं मुदितवदनं दक्षिणामूर्तिमीडे वटविटपि समीपे भूमिभागे निषन्नम् सकलमुनिजनानां ज्ञानदातारमारात् त्रिभुवनगुरुमीशं दक्षिणामूर्तिदेवं जननमरणदुःखच्छेददक्षं नमामि। चित्रं वटतरोर्मूलवृद्धाः शिष्याः गुरुर्युवा गुरोस्तु मौनव्याख्यानं शिष्यस्तु छिन्नसंशयः निधये सर्वविद्यानां विषजे भवरोगिणां गुरवे सर्वलोकानां दक्षिणामूर्तये नमः। ॐ नमः प्रणवार्धाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। ॐ विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मानि मायाय बहिर्वोद्भुतं यदा निद्राय यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेवाद्वयम् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये बीजस्यान्ततिवाङ्कुरो जगदितं प्रज्ञार्विकल्पं पुनः मायाकल्पितदेशकालाकलना वैचित्र्यचित्रीकृतं मायावीव विजृम्भयत्यपि महायोगी वयः स्वेच्छया तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये यस्यैव स्फुरणं सदात्मकसत्कल्पार्धकं भासते साक्षात् तत्त्वमासेति वेदवचसा यो बोधयत्याश्रितान् यः साक्षात्करणच्छेदवेन्न पुराणवृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये नानाच्छिद्रघटोदरस्थितमहादीपप्रभाभास्वरं ज्ञानं यस्य तु चक्षुरादिकरणाद्वारा बहिस्पन्दते जानामीति तमेव भान्तमानुभात्ये तत्समस्तजगत् तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये देहं प्राणमापीन्द्रियाण्यापि चलां बुद्धिं च शून्यं विदुः श्रीबालान्धजडोपमास्त्वाहामिति भ्रान्ता वृषंवादिनः मायाशक्तिविलासकल्पितमहाव्यामोहसंहरिणे तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसादृशो मायसमच्चदनात् सन्मान्द्रः करुणोपसंहारणतो यो भूत्सुषुप्तः पुमान् प्रागास्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये राहुग्रस्तदिवाकरेन्दुसादृशो मायसमच्चदनात् सन्मान्द्रः करुणोपसंहारणतो यो भूत्सुषुप्तः पुमान् प्रागास्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये बालादिष्वपि जग्रदादिषु तदा सर्वस्वस्थासपि व्यावृत्तसंवर्तमानमहमित्यन्तःस्फुरन्तं सदा स्वात्मानं प्रकटीकरोति भजतां मुद्रया भद्रया तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये विश्वं पश्यति कार्यकारणतया सस्वामि सम्बन्धितः शिष्यचार्यतया तदैव पितृपुत्रध्यात्मानाभेदतः स्वप्ने जागृति वाय एष पुरुषो माय परिभ्रमितः तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये भूरम्भास्यनलो नीलोम्बरमहर्नतो हिमांशु पुमान् इत्याभाति चराचरात्मकमिदं यस्यैव मूर्त्याष्टकं नान्यात् किञ्चन विद्यते विमृशतां यस्मात् परस्माद्विभो तस्मै श्रीगुरुमूर्तये नमः। इदं श्रीदक्षिणामूर्तये सर्वात्मत्वमिति स्फुटीकृतमिदं यस्मादमुष्मिन् स्तवे तेनास्वश्रवणात् तदर्थमननाद्यनात् च संकीर्तनात् सर्वात्मत्वमहाविभूतिसहितं स्यादीश्वरत्वं स्वतः सिद्ध्यै तत्पुनरष्टदपरिणतं चैश्वर्यं मा व्याहतम् इति श्रीमच्छङ्कराचार्य विरचितं श्रीदक्षिणामूर्तिस्तोत्रं సంపూర్ణం। ఓం నమ శివాయ। ఫ్రెండ్స్, నేను ఈ విధంగా రోజు పూజ చేసేటప్పుడైతే రోజు ఒకసారి దక్షిణామూర్తి స్తోత్రం అయితే చదువుకుంటాను ఫ్రెండ్స్। ఓకే ఫ్రెండ్స్, ఇది నచ్చితే ప్లీజ్ లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్। తప్పులుంటే క్షమించండి ఫ్రెండ్స్।